21 श्लोकी पवमान सुक्त। ओम सहस्राक्षं शतधारं शिविः पावनं कृतं तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतमन्तरिक्षं यस्मिन् वा पुरुषिषतः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुते द्यावा पृथिवी आपः पुता अथोस्वः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुते अहोरात्रे दिशः पुता उत येन प्रदिशः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतो सूर्याचन्द्रमसौ नक्षत्राणि भूत्कृतः सह येन पुताः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता वेदिर्ग्नयः परिधयः सह येन पुता तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतं बहिर्राज्यमथो हविर्येन पुतो यज्ञो वषट्कारो पुता हतिः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतो वीर्हि यवौ याभ्यां यज्ञो अभिनिर्मितः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता अश्वा गावो अथो पुता अजा वयः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता रुचः समानी यजुर्ब्राह्मणं सह येन पुतं तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता अथर्वाङ् गिरसो देवताः सह येन पुताः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता ऋतौ येनार्दवा एभ्यः संवत्सरो अधिनिर्मितः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता वनस्पतयो वनस्पत्या औषधयो वोरुधः सह येन पुताः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता गन्धर्वाप्सरसः सर्पपुण्यजनाः सह येन पुताः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुताः पर्वताः हिमवन्तो वैश्वानराः परिभुवः सह येन पुताः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता नद्यः सिन्धवः समुद्रः सह येन पुताः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुता विश्वदेवाः परमेष्टि प्रजापतिः तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतः प्रजापतिर्लोकं विश्वभूतं स्वराजभार तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतः स्तन इत्नुर्मापुत्सः प्रजापतिः तेन सहस्रधारेण पवमानः पुनातु माम् तेन पुतमुतं सत्यं तापदीक्षां पूतयते तेन सहस्रधारेण पवमानः पुनातु माम् येन पुतमिदं सर्वयद्भूतं यच्च भाव्यं तेन सहस्रधारेण पवमानः पुनातु माम्